श्री हरि शरणम। आप सभी को जय श्री राधे, जय श्री कृष्णा। अगर आप कर्मकांड, पूजा मंत्र विधि, स्तोत्र, व्रत कथा व सनातन धर्म से जुड़ी समस्त जानकारी प्राप्त करना चाहते हैं तो इस YouTube चैनल को अभी सब्सक्राइब करें। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवते प्रथमस्कन्धे सप्तमो अध्यायः। शौनक उवाच। निर्गते नारदेशूत भगवान् बादरायणः श्रुतवांस्तदभिप्रेतं ततः किं करोद्विभुः। सूत उवाच। ब्रह्मनद्यां सरस्वत्यामाश्रमः पश्चिमे तटे सम्याप्राशयति प्रोक्त ऋषीणां सत्रवर्धनः। तस्मिन् स्वा आश्रमे व्यासो बदरे षण्डमण्डिते उपस्पृश्य प्रणिदध्यौ मनः स्वयं। भक्तियोगेन मनसे सम्यक् प्रणिहिते मले अपश्यत् पुरुषं पूर्वं मायां च तदपाश्रयाम्। यया सम्मोहितो जीवा आत्मानं त्रिगुणात्मकं परोऽपि मनुते नरथं तत्कृतं चाभिपद्यते। अनर्थोपशमं साक्षात् भक्तियोगमधोक्षजे। लोकस्याजानतो विद्वांश्चक्रे सात्वतसंहिताम् यस्यां वै श्रूयमाणायां कृष्णे परमपुरुषे भक्तिरुत्पद्यते पुंसः शोकमोहभयापहा। सा संहितां भागवतीं कृत्वानुक्रम्य चात्मजं सुखमध्यापयामास निवृत्ते निरतं मुनिः। शौनक उवाच। स वै निवृत्तिनिरतः सर्वत्रोपेक्षको मुनिः कस्य वा बृहतीमेतमात्मा रामः समभ्यसत। सूत उवाच। आत्मा रामास्य मुनयो निर्गन्था अप्युरुक्रमे कुर्वन्तः हेतु किं भक्ति मित्थं भूतगुणो हरिः। हरेर्गुणाक्षितमतिर्भगवान् बादरायणिः अध्यगान् महदाख्यानं नित्यं विष्णुजनप्रियः। परीक्षितोऽथ राजर्षेर्जन्मकर्म विलापनं संस्थां च पाण्डुपुत्राणां वक्षे कृष्णकथोदयम्। यदा मृधे कौरवसृञ्जयानां वीरेष्वथो वीरगतिं गतेषु वृकोदराविद्यगदा विमर्श भगनो रुदण्डे धृतराष्ट्रपुत्रे भर्तुः प्रियं द्रोणिरिति स्म पश्यन् कृष्णासुतानां स्वपतां शिरांसि उपाहरद विप्रियमेव तस्य जुगोप्सितं कर्म विगर्हयन्ति। माता शिशूनां निधनं सुतानां निशम्य घोरं परिताप्यमाना तदा रुदद्बाष्पकलाकुलाक्षी तां सान्त्वयन्नाह किरीटमाली। तदा शुचस्ते प्रमृजामि भद्रे यद्ब्रह्मबन्धोः शिरयाततायिनः गाण्डीवमुक्तैर्विशिखैरुपाहरे त्वाक्रम्ययत्नास्यसि दग्धपुत्रा इति प्रियाम्बल्गुविचित्रजल्पैः सा सान्त्वयित्वाच्युतमित्रसूतः। अनवाद्रवदंसितोग्रधन्वा कपिध्वजो गुरुपुत्रं रथेन
तमापतन्तं सविलक्ष्य दूरात् कुमारहोद्विग्नमनारथेन पराद्रवप्राणपरे सुरर्व्यां यावद्गमं रौद्रभयाद्यथार्कः यदा शरणमात्मानमैक्षत श्रान्तवाजिनम् अस्त्रं ब्रह्मशिरो मेने आत्मत्राणं द्विजात्मजः अथोपस्पृश्य सलिलं सन्दधे तत्समाहितः अजानन्नोपसंहारं प्राणकृच्छ उपस्थिते ततः प्रादुष्कृतं तेजः प्रचण्डं सर्वतो दिशं प्राणापदमभिप्रेक्ष्य विष्णुं जिष्णुरुवाचः अर्जुन उवाच कृष्ण कृष्ण महाबाहो भक्तानां भयङ्करा त्वमेको दह्यमानानाम् अपवर्गोऽसि संसृतेः त्वमाद्यः पुरुषः साक्षात् ईश्वरः प्रकृतेः परः मायां व्युदस्य चित्शक्त्या कैवल्ये स्थितयात्मनि स एव जीवलोकस्य माया मोहितचेतसः विधत्से स्वेन वीर्येण श्रेयो धर्मादिलक्षणम् तथायं चावतारस्ते भुवो भारजिहीर्षया स्वानां चानन्यभावानां मनोध्यानाय चासकृत किमिदं सुतकुतो वेति देवदेव न वेद्म्यहं सर्वतो मुखमायाति तेजः परमदारुणं श्रीभगवानुवाच वेत्थेदं द्रोणपुत्रस्य ब्राह्ममस्त्रं प्रदर्शितं नैवासौ वेदसंहारं प्राणबाधे उपस्थिते नाह्यास्यान्यतं किञ्चिदस्त्रं प्रत्यवकर्षणं जह्यस्तत्रा तेज उन्नद्धमस्त्रज्ञो ह्यस्त्रतेजसा श्रुत उवाच श्रुत्वा भगवता प्रोक्तं फाल्गुनः परवीरः स्पृष्टवापस्तं परिक्रम्य ब्राह्मं ब्राह्माय सन्दधे संहत्यान्योन्यमुभयोस्तेजसे सरसमृते आवृत्य रोदसीखं च बभ्रिधातेर्कवह्निवत् दृष्ट्वास्त्रतेजस्तु तयोस्त्रिलोकान् प्रदहन्महत् दह्यमानाः प्रजाः सर्वाः सांवर्तकमंसत प्रजोपप्लवमालक्ष्य लोकव्यतिकरं च तं मतं च वासुदेवस्य सञ्जहारार्जुनोद्वयम् तत आसाद्य तरसा दारुणं गौतमीसुतं बबन्धामर्षतां राक्षः पशुं रसनया यथा शिबिराय निनिसन्तं दाम्ना बद्ध्वा रिपुं बलात् प्राहार्जुनं प्रकुपितो भगवानम्बुजेक्षणः मैनं पार्थार्हसि त्रातुं ब्रह्मबन्धोमिमं जहि योषावनागसः सुप्ता नवधे निशिबालकान् मत्तं प्रमत्तमुन्मत्तं सुप्तं बालं स्त्रियं जडं प्रपन्नं विरतं भीतं नारिपुं हन्ति धर्मवित् स्वाप्राणाय नियपरप्राणैः प्रपुष्णात्य घृणः खलः तद्वधस्तस्य हि श्रेयो यद्यो साध्याय धापुमान् प्रतिश्रुतं च भवता पाञ्चाल्ये शृण्वतो मम आहरिष्ये शिरस्तस्य यस्ते मानिनी पुत्रः तदसौ वध्यतां पाप आततयितायात्मबन्धुः भर्तुश्च विप्रियं वीर कृतवान् कुलपांसनः एवं परीक्षिता धर्मं पार्थ कृष्णेन चोदितः नैच्छद्धन्तुं गुरुसुतं यद्यप्यात्महनं महान् अथोपेत्य सुशिबिरं गोविन्द प्रियसारथिः न्यवेदयत्तं प्रियायै शोचन्त्या आत्मजान् हतान् तथा हृतं पशुवत् पाशबद्ध मवाङ्मुखं कर्मजोगोप्सितेन निरीक्ष्य कृष्णापकृतं गुरोसुतं वामस्वभावा कृपया ननामि च उवाच चाशान्त्यस्य बन्धनानयनं सति
मुच्यतामेष ब्राह्मणो नितरां गुरुः सरहस्यो धनुर्वेदा सविसर्गोपसंयमः अस्त्रग्रामश्च भवता शिक्षितो यदनुग्रहात् स एष भगवान् द्रोणः प्रजारूपेण वर्तते तस्यात्मनोर्धं पत्न्यास्ते नान्वगाद्वीरशुः कृपी तद्धर्मज्ञ महाभाग भवद्भिर्गौरवं कुलं व्रजिनं नार्हति प्राप्तुं पूज्यं वन्द्यमभीक्ष्णसः मारोदीदस्य जननी गौतमीपतिदेवता यथाहमृतवत्सार्ता रोदिभ्यः श्रुमुखी मुहुः यैः कौपितं ब्रह्मकुलं राजन्यैरजितात्मभिः तत्कुलं प्रदहत्याशु सानुबद्धं सुचार्पितं सूत उवाच धर्म्यं नान्यायं सकरुणं निर्व्यलीकं समं महत् राजा धर्मसुतो राज्ञाः प्रत्यनन्दवचो द्विजाः नकुलः सहदेवश्च युधानो धनञ्जयः भगवान् देवकी पुत्रो ये चान्येयाश्च योषितः तत्राहमर्षितो भीमस्तस्य श्रेयान्वधः स्मृतः न भर्तुर्नात्मनश्चार्थे यो हंसोक्तान् शिशून् वृथा निशम्य भीमगदितं द्रौपद्याश्च चतुर्भुजा आलोक्य वदनं शक्यो हृदमाह हसन्निव श्रीकृष्ण उवाच ब्रह्मबन्धुर्न हन्तव्य आततायैव धारणः मयैवोभ यमाम्नातं परिपाह्यनुशासनं कुरु प्रतिश्रुतं सत्यं यत्तत्सान्त्वयता प्रियं च भीमसेनस्य पाञ्चल्या मह्यमेव च सूत उवाच अर्जुनः सहसाज्ञाय हरेर्हार्दमथाशिना मणिं जहर मूर्धन्यं द्विजश्च सह मूर्धजं विमुच्य रशनाबद्धं बालहत्या हतप्रभं तेजसा मणिनाहीनं शिबिरान्निरयापयत वपनं द्रविणादानं स्थानान्निरयापणं तथा एष हि ब्रह्मबन्धूनां वधो नान्योऽस्ति दैहिकः पुत्रशोकातुराः सर्वे पाण्डवाः सह कृष्णया स्वानामृतानां यत्कृत्यं चक्रुर्निरहरणादिकम्। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे द्रोणनिग्रहो नाम सप्तमोस्तवः। श्रीकृष्णाचरणकमलार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः।